श्रीगुरुभ्यो नमः हरिः ओम् आगमार्थं तु देवानाङ्गमनार्थं रक्षतां गुरुघण्टारवन्नितं देवताह्वानलाञ्छनं एषरक्षो हरश्रीवान्तर्भाद्रनाथः अनेन घण्टामद्भृतवारयेत्ताम्रोहणं देहो देवालय प्रोक्तो जीवो देवस्नारिवः यजैरज्ञानन्माल्यं सोऽहं भावे अपूजयेत् उत्तप्तोऽचलकाञ्जनैररचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिकाविरजते स्तम्भैश्चहिमेषुवैः द्वारैश्चामरतराजखिजते शोभावहे मन्दिरेः तत्रान्यैरविचित्रशङ्करवरे प्रोद्भासते स्मृतेः मुक्ताजालवलं प्रमण्टवैदेश्रेष्ठसोपानकैः नानारत्ननिर्मितैष्टकलशैरत्नन्दरोभावकं माणिक्योज्ज्वलदीपदीप्तिरचिते लक्ष्मीविलासात्मनं ध्यायेन्मण्टपवर्तनेषु कलशैः एवमिदं साधकः मण्टपं ध्यात्वा द्वारपालकपूजां करिष्ये ॐ पूर्वद्वारे द्वारश्रीमहादात्रे नमः दक्षिणद्वारे द्वारश्रीमाचण्डान्वाप्रचण्डान्वः पश्चिमद्वारे द्वारश्रीमाध्वजानमः उत्तरद्वारे द्वारश्रीमहाशङ्खरिधजय नमः पुष्पनिधजय नमः द्वारपालकपूजां समर्पयामि ॐ ह्रीं परमात्माभ्यषेरगुरुपारम्पर्यक्रमेण स्वगुरुपादामृतं यावत्ताप्नोमि आदन्द्रसुरशिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कुम्भोदेवता आधारशक्तिमरासनाय नमः ऋषुद्वयाधितारोकादिरित्वनुष्ठनाधिता पञ्चधारयवान् देवी पवित्रं गुरुदासं कूर्मासनाय नमः अपसर्पन्तुरे भूताये भूता भूमिसंस्थिताः ये भूता विघ्नकर्तारस्तेरहंसर्वाचना तीक्ष्णवर्षः कायाकत्वान्तदहरोपमा भैरवायमत्भ्योमज्ञां धातुपरहते अपक्रान्तभूताद्याद्रेते भूमिमार्गाः सर्वेषां विरोधेन ब्रह्मकं मृतमारभे ॐ शं लं लं यम्मस्त्राय भरे ॐ गुङ्गुरुभ्यो नमः गणपतये मातुं दुर्गायै मातुं क्षेत्रमालागं सरस्वती मातं प्रमात्मैवः प्रणवस्य परब्रह्म ऋषिभिरेव गायत्रे छन्दः परब्रह्मप्रभात्मानेवदा प्राणायामे विनियोगः ॐ भूं भुवः ॐ भुवः वः ॐ निधावन्तवः ॐ सत्यम् भुवापोद्योतिर्होवनं ब्रह्मभूत्वस्वरों ॐ नमो नारायणाय गङ्गाद्या सर्वतीर्था सन्निहिरा सन्तोषी गङ्गे श्रीभागीरथे तच्छञ्जोरावृणीमहे गातुं यज्ञाजा गातुं यज्ञपदयरीमे स्वस्तिरस्वः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्विगातुभयशतमुन्नोऽप्सुरे पञ्चतुष्पदे ॐ शान्तिः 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 आत्मशरीरशुद्धिरस्तुकलशार्चनङ्गरिष्ये कलशस्य मुखे विष्णुकण्ठैर्प्रथमाविदाः मूले तत्र गोब्रह्मार्थे मातृगणात्माः मुक्षौतनागराद्रवे तत्र दीपा वसुन्धराः ऋग्वेरोधे द्रवेर्संवेदोऽस्तिद्रवः अङ्गीत्वैनाद्रवेकलहन्तुमाग्दात्र गायत्री सावित्र्यान्तरितः आयान्तु मम देहस्य दुर्लक्ष्यकारकाः सर्वे समुद्राश्रिततीर्थाः गङ्गे च वनेतैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु कलशदेवताभ्यो नमः ध्यान आपाहरादि षोडशोपचारपूजा समर्पयामि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनोऽध्यायेत् सर्वोपचान्तरे स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षान्तमाधारं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नृषे भव क्षम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वृतदेवता पृष्ठे वृदावतिस्तत्र अग्रे गङ्गासरस्वती पाञ्चजन्यायुक्तैवद्भगर्भाय देवहे तन्नशङ्करप्रौर्यात् पाञ्चजन्यायुक्तैवद्भगर्भाय देवहे तन्नशङ्करौर्यात् पाञ्चजन्यायुक्तैवद्भगर्भाय देवहे तन्नशङ्करौर्यात् शङ्खतीर्थं कलशोदकनिक्षिप्य देवस्य मूर्तिस्त्र प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मां प्रोक्ष्य शङ्खमध्यस्थन्तोजं ब्राह्मणं केरवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुधन्धेत् आत्मने नमः अन्तरात्मप्रमात्मैव गन्धपुष्पाक्षत धूपदीप नैवेद्य नमस्कारात् गोपचारपूजा समर्पयामि भोधिपदेविरूपस्मिन् उपसाक्षीषु विघ्नकृत यावत्कर्म समाप्तिः स्यात् तावत्तं पुरोधवा दीपाधारयन्त्रां महालक्ष्मी नमः षोडशोपचारपूजाः समर्पयामि ॐ सुमुखश्चैकरन्तश्च महागणादिषु पूर्णानुग्रहः पूर्णप्रसारत्यर्थं करिष्यमाणकर्मणः निर्विघ्नेन प्रतिमाप्त्यर्थं महागणपतिप्रसारत्यर्थं महागणपतिपूजां करिष्ये ॐ गणानां त्वा गणपतिं भवामहे कविं कवीरवशवस्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोदिभिश्रीसादनम् ॐ भूद्भुवस्वरों ह्रीं महागणाधीश्वरम् आवाहयामि आवाहित महागणाधीश्वराय नमः मुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि ध्यानं समर्पयामि आवाहनं पाद्यम् अर्घ्यम् आत्मयं स्नानमुस्रो धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां
धूपोऽयं प्रतिगृह्यतां साध्यं त्रिवर्तयुक्तं वह्निना ज्योतिर्मृजा दीपं ग्रहाणदेवेशा त्रैलोक्यतिविलापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दसदिनारे युता तत्सवितृवरे निमृगोदे श्रीमिहिति योजोर्योर्यातकं प्रतीभव सत्यं त्वर्थेन परिषिञ्चामि महागणपतिर्वनिवेद्यार्थे इदं कदलीफलं च महानैवेद्यं निवेदयामि तत्सदवस्तु अमृतवस्तु स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा ज्ञानाय स्वाहा प्राणाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये प्रमाणिं समर्पयामि महागणपतये नमः समर्पित कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने योगः नीराजनार्थे पुष्पाक्षरां समर्पयामि सकलाराधनीस्वर्तमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य पतिनामयकं हितेन प्रजापति रामश्वं पोषदित्वासनो वनाधीर्षे क्षेत्रमानाय नमः वास्तोस्पतये नमः प्रार्थयामि नमस्करोमि सर्वक्षेत्रमानव अस्तोस्पतिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवृत्राग्रे भूतस्य जातपुत्रेक आसीत् तथाधार पृथिवीं जापते माङ्गस्मै देवाय हविषा विधेमा सुवर्णपुष्पदक्षिणां समर्पयामि ओम सुमुखश्रीकरन्तश्चाकपिलोकजगन्नकः लम्बोदरष्टविकटो विघ्नारो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पारचन्द्रोगजाननः द्वादशीतानि नामानि यः पठेत् विद्यारपि विद्यारम्भे विवाहे च प्रवेशे मेधा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य जायते पुत्राम्बरधरं विष्णुं हरिवरणं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ओम स्वस्ति श्रीकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराध्यजा प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वयोस्वतमनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर् दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनरकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवार्यस्ति संवत्सराणां मध्ये क्रोधिनां संवत्सरस्य दक्षिणाजने वर्षऋतु भाद्रपदमासे शुक्लपक्षेऽद्य तृतीयायां तिथौ वासरस्तु भार्गवमासयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुर्दक्षे द्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादयोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्मविशेषण इदानीन्तरमनुष्ये द्विजन्मविशेषं प्राप्तरतोः आशानाम्याः आश्लेषानकृते कर्काटकराशौ जातस्य जातायाः चन्द्रशेखरनामधेयस्य रेवतीनक्षत्रे मीनराशौ जातस्य वेङ्कटेशनामधेयस्य मृगदानक्षत्रे जातस्य सोमशेखरनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य कुशालप्पनामधेयस्य आर्द्रानक्षत्रे मिथुनराशौ जातस्य सोमशेखरस्वामिनामधेयस्य पुनर्वसोनक्षत्रे मिथुनराशौ जातस्य तिलक्नामधेयस्य विशाखानक्षत्रे तुलाराशौ जातस्य हरीशकरिक्कळनामधेयस्य पुनर्वसोनक्षत्रे जातस्य शङ्करय्य राजय्यमठपतिनामधेयस्य मूलानक्षत्रे जातस्य अक्षयनामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य दीपक्नामधेयस्य आश्लेषानक्षत्रे जातस्य मल्लिकार्जुननामधेयस्य मूलानक्षत्रे जातस्य अरुणगौडनामधेयस्य विशाखानक्षत्रे जातस्य मनोहरनामधेयस्य मघानक्षत्रे जातस्य चिदानन्दनामधेयस्य रेवतीनक्षत्रे जातस्य कृपाश्रीनाम्न्याः आर्द्रानक्षत्रे मिथुनराशौ जातस्य शिवरामभट्टनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य निर्मलानाम्न्याः विशाखानक्षत्रे जातस्य परमेश्वरगुप्तानामधेयस्य अनुराधानक्षत्रे जातस्य सुजाता गजेन्द्रनामधेयस्य शतभिषानक्षत्रे जातस्य रञ्जूनामधेयस्य उत्तराषाढानक्षत्रे जातस्य गुरुप्रसादनामधेयस्य मृगशिरानक्षत्रे जातस्य श्रीपादनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य समर्थरामनामधेयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य शिवनारायण भट्टनामधेयस्य भरणीनक्षत्रे बेसराशौ जातस्य अंजना बसवराज होम्बळनामधेयस्य मीनराशौ जातस्य शाम्भवीनाम्न्याः पूर्वाभद्रगुणीनक्षत्रे जातस्य ऐश्वर्या बीदीनाम्न्याः विशाख अश्विनीनक्षत्रे जातस्य सञ्जूताण्डेलनामधेयस्य रोहिणीनक्षत्रे जातस्य महेशनामधेयस्य शुभनक्षत्रे शुभराशौ जातस्य शिवाङ्कगौडनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य शेखरसुब्रह्मण्यनामधेयस्य श्रवणानक्षत्रे मकरराशौ जातस्य अक्षदानाम्न्याः मेषराशौ जातायाः किरणनामधेयस्य स्वातिनक्षत्रे जातस्य अपूर्वानाम्न्याः कृतिकानक्षत्रे जातायाः तोपेगौडनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य अक्षरानाम्न्याः नामधेयस्य स्वातिनक्षत्रे जातस्य स्वातिनाम्न्याः उत्तराषाढानक्षत्रे जातस्य गणेशनामधेयस्य रोहिणीनक्षत्रे जातस्य
रम्या नाम्याः स्वाति नक्षत्रे जाता जाः चिदानन्दनामधेयस्य रेवती नक्षत्रे जातस्य पृथ्वी नामधेयस्य कृतिका नक्षत्रे जातस्य साकेत भण्डारी नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य मंजुला नाम्याः उषा नाम्याः अश्विनी नक्षत्रे जाता जाः गोविन्द नामधेयस्य शुभ नक्षत्रे शुभराशौ जातस्य अविनाश कुन्दापर नामधेयस्य श्रवणा नक्षत्रे जातस्य अभिषेक उर्नडकर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य रंजिता अमीन नामधेयस्य नाम्याः शुभ नक्षत्रे शुभराशौ जातस्य यशोधरा नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य योगिता नाम्याः मूला नक्षत्रे जाता जाः नागराज नामधेयस्य अनुराधा नक्षत्रे जातस्य शुभम प्रकाश वड्डर नामधेयस्य अश्विनी नक्षत्रे जातस्य प्रसाद इळवत्ति मठ नामधेयस्य पूर्वाफल कुनी नक्षत्रे जातस्य स्कंद नामधेयस्य स्थान नक्षत्रे जातस्य सहना मोहन कुमार नामधेयस्य शतजा नक्षत्रे जातस्य रवीन्द्रबाबु नामधेयस्य मघा नक्षत्रे जातस्य ईशा नाम्याः मीनराशौ जातस्य जाता जाः चिदानंद नामधेयस्य रेवती नक्षत्रे जातस्य दीपक नामधेयस्य पुष्या नक्षत्रे जातस्य राजेश नामधेयस्य चित्ता नक्षत्रे जातस्य श्रीकांत नामधेयस्य श्रवणा नक्षत्रे जातस्य लिंगराज नामधेयस्य अनुराधा नक्षत्रे जातस्य अभि नामधेयस्य मघा नक्षत्रे जातस्य भुवनेश्वर नामधेयस्य भूना नक्षत्रे जातस्य सनत रेड्डी हल्लूर नामधेयस्य मघा नक्षत्रे जातस्य निरंजन नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य हरीश कुमार नामधेयस्य पुष्या नक्षत्रे जातस्य वेद्या नाम्याः मृगशिरा नक्षत्रे जाता जाः श्रीनिवास नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य उदयनारायण भट्ट नामधेयस्य तुला राशौ जातस्य प्रबोध कुमार नामधेयस्य उत्तराफल कुनी नक्षत्रे जातस्य सनत सुवर्ण नामधेयस्य शतविषा नक्षत्रे जातस्य श्रीनिवास नामधेयस्य उत्तराषाढा नक्षत्रे जातस्य कीर्तन नामधेयस्य मृगशिरा नक्षत्रे जातस्य काव्या पार्शिव नामधेयस्य कृतिका नक्षत्रे जातस्य शिवकुमार हिरेमठ नामधेयस्य श्रवणा नक्षत्रे जातस्य अर्पिता नाम्याः रोहिणी नक्षत्रे जाता जाः विनुषा नाम्याः शतभिषा नक्षत्रे जाता जाः विश्वेश्वर शर्मणः मृगशिरा नक्षत्रे जातस्य वाणी नाम्याः पूर्वाभाद्रा नक्षत्रे जाता जाः शिल्पा नाम्याः उत्तराषाढा नक्षत्रे जाता जाः उदय कुमार नामधेयस्य कृतिका नक्षत्रे जातस्य नागराज रामपाटील नामधेयस्य अनुराधा नक्षत्रे जातस्य शेखरगौड नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य दत्त हनुमंत मनवड्डर नामधेयस्य अश्विनी नक्षत्रे जातस्य संध्यामणि नाम्याः शतभिषा नक्षत्रे जाता जाः दिव्यानंद नामधेयस्य उत्तराफल कुनी नक्षत्रे जातस्य सुंदर नामधेयस्य कृतिका नक्षत्रे जातस्य विनयश्याम शर्मणः चित्ता नक्षत्रे जातस्य शिवराम नामधेयस्य आश्लेषा नक्षत्रे जातस्य विजय कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य ज्योति मोहन नामधेयस्य श्रवणा नक्षत्रे जातस्य शिवप्रसाद नामधेयस्य श्रवणा नक्षत्रे जातस्य रमेश आचार्य नामधेयस्य चित्ता नक्षत्रे जातस्य सतीश रामप्प गोनेर नामधेयस्य उत्तराफल कुनी नक्षत्रे जातस्य नंदीश शट्टर नामधेयस्य अश्विनी नक्षत्रे जातस्य सन्नम्मानां याः पुष्या नक्षत्रे जाता जाः सर्वेषां सह कुटुम्बानां क्षेमस्थैर्यवीर्य अभयानुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु जाग्रत्स्वप्नव्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः काम क्रोध लोभ मोह मदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रभुराजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरूप्यवरस्तेजशूद्रप्रेष्यत्व अन्त्यहीन सख्य सुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्रहरणादि आतताजित्वदोष परिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरण निमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सकलीकरणानां परिमीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जागृतः सकर्कृतानाम् अज्ञानतश्चाभ्युत्थानां निरन्तराभ्युत्थानां चिरकालाभ्युत्थानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानां पुनोदरार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं
परे कृतक्रियमाणकरिष्याण सकल मन्त्रतन्त्रयन्त्रौषध विषचूर्णप्रयोगकृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रयनिवृत्त्यर्थं गृहे वसतां विपदां च नस्तां च नैरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधां च तेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्री बसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्री बसवेश्वर क्षेत्रे संकल्पित जीर्णोद्धार कार्यः निर्विघ्नेन प्रथमाप्त्यर्थं श्री बसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थं श्री परमेश्वर प्रीत्यर्थम अतिरुद्र महायाग महाप्रायश्चित्रमंगल शिवाराधनं च अक्षरकोटि भजज्ञानाधनं कर्म करिष्ये इदानीं शिवाराधनं कर्म करिष्ये। ओं नमो भगवते रुद्राय हरि ओं नमस्ते रुद्रमन्यम उदोदशभे नमः नमस्ते अस्तधन्वने बाहुभ्यां हृदये नमः यात ईशो शिवतमा शिवं बभूते धनुः शिवासर्व्याजात वरजानो रुद्रवरजा ओं नमो हिरण्यवाहवे आञ्जेतिशान्द्रते नमो नमोक्षेभ्यो हरिकेते पुत्रोनामृते नमो नमः सत्यञ्जलाय ऋषीपदे पथीनामृते नमो नमो व्याधिनेन्दानामृते नमो नमो हरिकेशायोपवीतिने पुष्टानामृते नमो नमो भवस्य हेत्यै जगतां हृदय नमो नमो रुद्राज तावदे क्षेत्राणामृते नमो नमः सूताजाहं जागवनानामृते नमो नमः रोहिताय स्थपतजेक्षाणामृते नमो नमः मन्त्रिणे वानिजागक्षाणामृते नमो नमो भवन्तजे मारिवस्ताजौषधीनां पतजे नमो नमः उच्चैर्घोषाय क्रन्दजदेवतीनामृते नमो नमः कृष्णवीताविधावते सत्त्वनां पतजे नमः नमः सहमानाय व्याधिनीनामृते नमो नमः ककुभाय निषंगिणे अस्ते दानामृते नमो नमो निषंगिणे इषदेवतेस्कराणामृते नमो नमो वञ्चदेवरिन्द्रेस्ताजूरामृते नमो नमो देवते परिचरायारण्यानामृते नमो नमः सकाविभ्यो दिघागं सद्भो भक्तामृते नमो नमः सवद्भो नक्तञ्जरद्भट्टगन्तानामृते नमो नमः उष्णीषणेग्रचरालकुलञ्चानामृते नमो नमः इषवद्भ्यो तन्माविभ्यस्तभो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तभो नमो नमः आयच्छद्भ्यो विषदभ्यस्तभो नमो नमः सिद्धो विद्युद्भ्यश्च भो नमो नमः आसीनेभ्यश्चरानेभ्यश्च भो नमो नमः सुपद्भ्यो जाग्रद्भ्यश्च भो नमो नमः तिष्ठद्भ्यो तावद्भ्यश्च भो नमो नमः सभाभ्यश्च भो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च भो नमः नमः व्याधिनेभ्यो विद्यन्तेभ्यश्च भो नमो नमः उगणाभ्यश्च कुम्भतेभ्यश्च भो नमो नमः क्षेभ्यो क्षपतिभ्यश्च भो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमः गणेभ्यो गणपतिभ्यश्च भो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमः महद्भ्याक्षुल्लकेभ्यश्च भो नमो नमः ऋषिभ्यो रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यश्च भो नमो नमः क्षत्रिभ्यः संगहेतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कन्मारेभ्यश्च भो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नमः ईशवृद्धो मृगभ्यश्च भो नमो नमो मृगजोभ्यस्त्वनिभ्यश्च भो नमो नमः श्वभ्यस्तपतिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्धिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो मीढुत्तमाय च शुभदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च वृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेचाजिराय च नमः शीघ्रिजाय च शीभ्याय च नमः ऊर्जाय च वृष्टिञ्जाय च नमः स्तोत्रस्याय च दीप्याय च नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय नमो मध्यमाय नमो जघन्याय बुद्धिजाय नमः सोभ्याय प्रतिधर्याय नमो याम्याय क्षेम्याय नमः पूर्वर्याय खल्याय नमः श्लोक्याय धान्याय नमो भन्याय कक्षाय नमः श्रवाय प्रतिश्रवाय नमः आश्रयणाय आशुरथाय नमः शूराय विभिन्दते नमो ब्रह्मणे वरोधिने नमो बिल्मिने कवचने नमः श्रुताय श्रुतसेनाय नमो दन्दुभ्याय दाहनद्याय नमो धृष्टवे प्रवृषाय नमो धूताय प्रहिताय नमो निघ्नेते सुधृते नमस्तेक्ष्णे वेदाय घुरे नमः स्वायुधाय सुधन्वने नमः श्रुत्याय पथ्याय नमः कात्याय नेप्याय नमः स्तूद्याय सरस्याय नमो नाद्याय वैशन्ताय नमः कूप्याय दात्याय नमो वर्षाय वर्ष्याय नमो मेघ्याय विद्युत्याय नमः एध्याय दात्याय नमो वात्याय रेश्मियाय नमो वास्तव्याय वास्तुवाय नमः सोमाय रुद्राय नमस्ताम्राय दारुणाय नमः शृंगाय नमः शुभदे नमः उग्राय भीमाय नमो ग्रेवधाय रूरेवधाय नमो हंत्रे हरीयसे नमो वक्षेभ्यो हरिकेटेभ्यो नमस्ताराय नमः शंभवे वयोभवे नमः शंकराय मयस्कराय नमः शिवाय शिवतराय नमस्तीर्थ्याय कूल्याय नमः पार्याय भार्याय नमः प्रतरणाय तोत्रणाय नमः आतार्याय लाद्याय नमः शिष्याय भेन्याय नमः सिगत्याय प्रवाह्याय
नम हिरण्यानिद प्रपथ्यानिद नमः किंशलाचक्षणानिद नमः कवर्तनेद पुलस्तयेद नमो गोष्ठ्यानिद गृह्यानिद नमस्तल्प्यानिद गेह्यानिद नमः काट्यानिद कक्वरेष्ठानिद नमो हृदयानिद दिवेष्ठानिद नमः पाकं भव्यानिद रजस्यानिद नमः शुष्क्यानिद हरित्यानिद नमो लोप्यानिदोल्प्यानिद नमः ऊर्व्यानिद सौम्यानिद नमः पर्ण्यानिद वर्णहत्यानिद नमो उपगुरमाणादिदाभिघ्रतेत नमः आक्षिरतेत प्रक्षिरते च नमो वक्किरिकेभ्यो देवानागमसजेभ्यो नमो क्षीणकेभ्यो नमो चिन्नत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अंधसस्त्वते दरिद्रं नीललोहिता ओम शांति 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 महाभिषेक स्नानं करिष्ये ओम नमो भगवते रुद्राय हरिः ओम नमस्ते रुद्रमन्यव उदोदशमे नमः नमस्ते सुनन्वने बाहुभ्यामृते नमः जात ईशु शिवनमाशुं भवते नमः शिवाशरव्याजातवदजानोर्तृणजाते रुद्रशिवानोर्घोरापापकाशिनी तजानस्त्रवाक्षन्द्रवजागरिषन्ताभिचाकषीः यामिशुङ्गृषन्तहस्ते बृहत्तरे शिवाङ्गृत्राङ्गुर्माहिकं ते स्पृशन्तकर शिवेन उतसात्वागृषाच्छावदामि यथा नस्रवमिद्यकरजक्ष्मकं सुमरा असत अध्यबोधदधिवक्ता प्रथमो दैव्यो विषगहेकस्सर्वान्धर्वाश्रयासाञ्जः असौ यस्ताम्रो अरुणवदभद्रसुङ्ग्रहाये देवागं रुद्रा अभितो विक्षुषिता सहस्रशो वीरागम्भेन जीवः असौ योगसर्पतनीलग्रीवोगलोहितः उदयनं गोपा अदृशन्नदहार्यः उदयनं विश्वाभूतार्धरष्टोदयादिनः नमोऽस्तु नीलग्रीवादिसाक्षात् नमः प्रमुञ्चधन्वनस्तोभयोरार्तयोर्ज्यां याष्टदेहस्तैषवः परातापगवोपा अमतत्यदनस्तकं सहस्राक्षरदेशुधे निशीर्यसल्यानां मुखाशिवो नस्वनाभवा विद्यन्दनोक्तवर्तिनो विशल्यो बाणवागमुतानेशन्नस्येजव आपुरस्त्रिसङ्गतिः जातेः धर्मेणुत्तव हस्ते बभूवते धनुहोतजास्मान् विश्ववस्तुभजक्ष्मदा परिभुजा नमस्ते स्वादिधाजानातुताभिष्टवे उभाभ्यां तदेर्वो बाहुभ्यां तवदन्वरे परिते सन्तरोहेतरस्नान् वर्णक्तो विश्वतः अथो जगषुदस्तवारे अस्मन्निषेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय विकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाङ्गप्रतेर्मोर्व वृक्षेभ्यो हरिकेशेभ्योऽमृतेर्मोर्व सुस्पञ्जराय ऋषीपते पथीनामृतेर्मोर्वोभ्योषायुर्व्याधिनेन्नामृतेर्मोर्वो हरिकेशायोपवीतने भवस्हेत्ते जगतामृतेर्मोर्वो रुद्राजात्वाविरे क्षेत्राणां पतजे नमो नमः सूताजाहुञ्जायवनानामृतेर्मोर्वो रोहिताय सपर्जे वृक्षाणामृतेर्मोर्वो भृणेवालिदा वृक्षाणामृतेर्मोर्वो भवन्तदेवानिवस्त्रायुषधीनां पतजे नमो नमः उच्चैर्घोषाजा क्रन्दजदेवतीनामृतेर्मोर्वः नवीताजिनामते सत्वरां पतजे नमः नमः सहमानाय व्याधिराव्याधिने अमृतेर्मोर्वकुभाय निषङ्गणे स्तेनामृतेर्मोर्वो निषङ्गण इषुनिमते तस्कराणामृतेर्मोर्वो देवरिन्द्रेस्ताजूरामृतेर्मोर्वो निचेरवे परिचराजारण्यानामृतेर्मोर्वस्सकाविभ्यो दिशागं सुभ्यो वस्त्रामृतेर्मोर्वो सुमभ्यो नक्षञ्जरद्भ्यो प्रगन्तानामृतेर्मोर्व उष्णीषणे गिरिचराजकुलञ्जानामृतेर्मोर्व इषुमभ्यो तन्वाविभ्यश्च भोरमोर्म आत्मानेभ्यः प्रतिदधानेभ्यश्च भोरमोर्म आयच्छद्भ्यो विसृजद्भ्यश्च भोरमोर्मोऽस्यद्भ्यो विद्युद्भ्यश्च भोरमोर्म आसीनेभ्यश्च दानेभ्यश्च भोरमोर्म सुतभ्यो जाग्रद्भ्यश्च भोरमोर्मस्तिष्ठद्भ्यो दावद्भ्यश्च भोरमोर्म सुधाभ्यश्च वावरिभ्यश्च भोरमोर्म अश्वेभ्योऽष्टपदिभ्यश्च भो नमः नमो भवाय च रुद्राय नम आव्याधिनेभ्यो विच्छिन्देभ्यश्च भोरमोर्म उगुणाभ्यश्च मथेभ्यश्च भोरमोर्म वृक्षेभ्यो वृक्षपतिभ्यश्च भोरमोर्म प्रातेभ्यो प्रातपतिभ्यश्च भोरमोर्म गणेभ्यो गणपतिभ्यश्च भोरमोर्म विरूपेभ्यो विश्वरूपेभ्यश्च भोरमोर्म महद्भ्याक्षुल्लकेभ्यश्च भोरमोर्म रथेभ्योऽर्थेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भोरमोर्म सेनाभ्यश्च भोरमोर्म क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलालेभ्यः कन्मारेभ्यश्च भो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नमः ईशोकृद्भ्यो तन्मकृद्भ्यश्च भो नमो नमः मृगजभ्यश्च भो नमो नमः स्वभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युत्तकेताय च नमः सहस्राक्षाय च शतसन्वने च नमो गिरिशाय च शिपिपिष्टाय च नमो भीष्माय च पदये च नमो कृष्णाय च वामनाय च नमो बृहदे च मनुषीयसे च नमो वृद्धाय च संवर्धने च नमो अग्रियाय च प्रथमाय च नमः आशवेचाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वस्तुन्याय च नमः स्तोतस्याय च दीप्त्याय च
नमो ज्येष्ठानिकनिष्ठानत नमः पूर्वदानिदावरदाच नमो मध्यमानिदावृद्धान नमो विहन्यानिद बुद्धिजानत नमः सोऽभ्यानिद प्रतिहर्यानिद नमो याम्यानिदक्षेम्यानिद नमः पूर्वर्यानिद खल्यानिद नमः श्लोक्यानिदावधान्यानिद नमो ज्ञानिद कक्ष्यानिद नमः श्रवानिद प्रतिश्रवानिद नमः आशुरेणानिद असुरथानिद नमः शूरानिदावभिन्नतेद नमो ब्रह्मणेद परोथिनेद नमो बिल्मिनेद कवचनेद नमः श्रुताय च श्रुतसेनानिद नमो दन्दुभ्यानिदाहन्यानिद नमो दुष्टवेद प्रवृषानिद नमो धूतानिद प्रहितानिद नमो धिग्नेते श्रुते च नमस्तीक्ष्णेद वेदागुणेद नमः स्वायुधानिद सुनन्दनेद नमः सुत्यानिद वत्यानिद नमः कात्यानिद नीप्यानिद नमः सूद्यानिद सरस्यानिद नमो नाद्यानिद वैशन्तानिद नमः कूप्यानिद आवत्यानिद नमो वर्षानिद वर्षानिद नमो मेघ्यानिद विद्युत्यानिद नमः एध्यजानिद नमो वात्यानिद रेष्ट्यानिद नमो मास्तुज्यानिद मास्तुवानिद नमः सोमानिद रुद्रानिद नमः साम्रानिद अरुणानिद नमः शृङ्गानिद नमः शुभददेद नमो उग्रानिद भीमानिद नमो ग्रेवधानिद दूरेवधानिद नमो हन्त्रेद हन्यसेद नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तारानिद नमः शम्भवेद मजोभवेद नमः शङ्करानिद मयस्करानिद नमः शिवानिद शिवतरानिद नमः तीर्थ्यानिद कूल्यानिद नमः पार्यानिद भार्यानिद नमः पुत्रनानिद पौत्रनानिद नमः आचार्यानिद आद्यानिद नमः शस्त्रानिद भेन्यानिद नमः श्रेष्ठ्यानिद प्रवाक्यानिद नम इरण्यानिद प्रपथ्यानिद नमः किंसलानिद दक्षिणानिद नमः कवर्धनेन परस्वेद नमो गोष्ठ्यानिद यक्ष्यानिद नमः सल्प्यानिद गेष्ट्यानिद नमः कात्यानिद गह्वरेष्ठानिद नमो ओकरय्यानिद वेष्ट्यानिद नमः पाकं सत्यानिद रस्यानिद नमः शुष्क्यानिद हरित्यानिद नमो लोप्यानिद लोप्यानिद नमः ओर्व्यानिद ओर्व्यानिद नमः पर्ण्यानिद वर्णसत्यानिद नमो ब्रह्माणानिद अभिघ्नरेद नमः आक्षरेद प्रक्षिरेद नमो किरिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो जन्मकेभ्यो नमः आनिहृदेभ्यो नमः आमियुक्तेभ्यः द्रापे अन्धसत्पदे दरिद्रनीलरोहिता येषां पुरुषाणां येषां पशूनाम् आभेर्मारोवो येषां किञ्चनाभवत् याते रुद्रशिवादनो शिवा विश्वाः वेषति शिवा रुद्रस्य भेषति ददानवजीवसे इमागुं रुद्राय तपसे वर्धने क्षरद्वीराय प्रभरामहे पतिं यथा नश्यमसद्विपदे ततुस्त्रे विश्वं पुष्टङ्ग्रामे स्पन्दनातुरं मृडानो रुद्रो ब्रह्मयस्कृतक्षेद्वीराय नमसा विधेवते यच्छन्दजोस्तवरुणाय देवता तदश्यामतवर्द्रप्रणीतौ मानो महान्त उत मानो अर्भकं मानो क्षन्द उत मानुक्षितं मानो पथे पितरं मोदमातरं प्रजामानस्पदगोरुत्रवैरिषः मानस्तोकेतन जयमान आजुषि मानो गोषुमानश्वेश्वरीरिषः वीरान् मानो रुद्रभावितो वधेरहृत्वं दौर्वसा विधेवते आरात्ते गोघ्न उत पूर्वघ्ने क्षरद्वीराय सुम्नवस्ते ते अस्तु रक्षाचनो अधिजरे प्रोक्यधाचरश्चर्मयच्छद्विरः स्तुहिश्रुतङ्गर्तसञ्जुपानं मृगन्नभीमुपहत्तमुग्रं मृडाचरित्रेर्ग्रस्तमानो अन्यन्ते स्तनिवबन्धुसेनाः परिणोरुद्रस्य हेतुर्वृणक्त्वनिप्रेषस्य दुर्मदृघायोः अवस्थिरामघवद्वस्तनश्रुवेन्द्रस्तोकाय धनजायमृडया मीढुष्टमशिवतमशिवो न सुमनाभव परमे वृक्ष आयुसन्निधानकर्तिं मदान आदरविनाकं बिभ्रताकहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतजोऽन्यवस्मन्निपवन्ताः सहस्राणि सहस्रदाबाहुभोस्तव हेतजः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राणि भूम्यां येषाकं सहस्रजोदने विधन्वार्मसि अस्मिन्महत्तर्णवे अन्तरिक्षे भवाधि नीलग्रीवाशितिगन्धा श्रवाधाक्षमादराः नीलग्रीवाशितिगन्धारिपुं रुद्रावपश्यताः ये वृक्षेषु नीलग्रीवाविलोहिताः ये भूतानापतिवरदोऽभिषेकाः सक्कवर्धिनः ये अन्येषु विद्यन्ते पात्रेषु पुरोचनान् ये पथाम्बतिरक्षितैलवराजुषः ये तीर्थानि प्रतरन्धृगावन्तोर्षङ्गिनः एतावन्दष्टभूजागं षष्ठदिशो रुद्राविदस्थिरे तेषागं सहस्रजोदने विसन्वार्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिविजेषावन्नम्बातो वृषभशवस्तेभ्यो दशप्ताचेर्दशदक्षिणा दशप्रदेशेर्दशोदेशेर्दशोर्द्वास्तेभ्यो नमस्ते नो प्रदयन्दुतेजं विष्णो यश्च नोद्वेष्टितं बोधं भेरधामि हर नमः पार्वतीपदे हर हर महादेव त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयुतं पाशा मृत्यो मृत्याजन्तवे तान् यज्ञस्य मानिडा सर्वान् वैनामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवोम् अग्ना विष्णु सदोषते पावृद्धन्तु वाङ्गिरः अग्निर्वाचेऽभिनागतं महाभिषेकस्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धान् समर्पयामि क्षतान् समर्पयामि पुष्पाणि च समर्पयामि नामपूजां करिष्ये ॐ वामाजीर्मा ज्येष्ठाजीर्मा रौद्रीर्मा कालीर्मा कलविकलनीर्मा बलविकलनीर्मा बलप्रमथिन्नीर्मनोन्मन्नीर्मा नमस्ते पूजां समर्पयामि
ओं नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगवत्पीठात्मने नमः सुवर्णपीठं कल्पयामि स्वात्मसमस्तवजं शुद्धं त्वामद्य परमेश्वर अरण्यामिव हव्याशं मूर्त्या वावाहयाम्यहम् ओं भूर्भुवस्वरों सशक्ति सांगसायुधवाहन सपरिवार सर्वालङ्कारभूतश्री साम्बुदाशुरुद्रार्वः ओं भूर्भुवस्वरों आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव निरुद्धो भव अवगण्डितो भव मृदीर्णो भव व्याप्तो भव स्पन्दवरदो भव क्षमस्वासान्निध्यं कुरु ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् इदमर्घ्यमिदमर्घ्यं वामदेव ऋषिपं तिष्ठन्तः सदाशिवरुद्रोरेविता बिभ्रद्दोर्भिकुठारं मृगमभजभयवरो सुप्रसन्नो महेशः नानालङ्कारदीप्तं सरसितनिलयो व्याघ्रधर्मात्मासाः तेजो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः रक्षः कोटिरकोटिघटितधूननोच्चिष्करोत्तुङ्गमौलिः लं पृथिव्यात्मने गन्धं प्यामि आकाशात्मने पुष्पं प्यामि वायुवात्मने धूपं प्यामि धमपदात्मने नमः नैवेद्यं प्यामि संसोमात्मने ताम्बूलं समर्पयामि गन्धार्पञ्चोपचारितं पूज्य सकलाराधनैस्वर्तितमस्तु द्वादश नाम पूजां करिष्ये ओं महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीव्रजे नमः रुद्राय नमः शिवाय नमः द्वादश नाम पूजां समर्पयामि ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये धूपमाघ्रापयामि दीपं दर्शयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि राज्यन्द्रवत्संयुक्तमन्यथा ज्योतिर्मया दीपं ग्रहाण देवेशा त्रैलोक्यतिमिरापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दस्विधाने यथा तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो प्रचोदयात् छम्मवृदी भव सत्यं दुर्तेरपरिषञ्चामि महागणाधीश्वराय नमः साम्बसदाशिवरुद्राय नमः नैवेद्यार्थे इदं नालिकेरखण्डं जगदलीफलं च महानिवेद्यनिवेद्यामृतमस्तु अमरो वस्त्रपति स्वाहा ओं प्राणाय स्वाहा ओं अपानाय स्वाहा ओं ध्यानाय स्वाहा ओं दानाय स्वाहा ओं समानाय स्वाहा ओं ब्रह्मणे स्वाहा कृपया प्रर्ह्यतामध्यमध्यमतमानीयं समर्पयामि महागणाधीश्वराय नमः साम्बसदाशिवरुद्राय नमः समर्पितनालिकेरखण्डं च कदलीफलं च महानिवेद्यं विसर्जयामि तृप्तिरस्तु अधिक पुण्यफलप्राप्त्यर्थे वेदोक्तमङ्गलनीराजने विनियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय वक्रतुण्डाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदाय नमः सर्वभूतनाय नमो ओंकाराय नमः अघोरेभ्यो घोरेभ्यो सर्वेभ्यो पुरुषाय महादेवाय देवहि प्रचोदयात् ईशानस्रवविज्ञानामीश्वरसर्वभूतानां एकदैवदधाति मङ्गलनीराजदीपं दर्शयामि रक्षान्धारयामि ओं गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिभिः श्रीविघ्नेश्वराय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकानाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः यो वेदादो स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतले तस्य परस्य महेश्वरः वेदोक्तमन्त्रपुष्पाञ्जलिर्पयामि यानि कानि च पापानि धर्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणे पदे पदे पापोऽहं पापात्मा पापसम्भवः त्राहि मां कृपया देवशरणागतवत्सला प्रदक्षिणनमस्कारादि सर्वोपचारपूजां समर्पयामि पश्चात् प्रसन्नपूजां करिष्ये
महादेवाय नमः महेश्वराय नमः शंकराय नमः विष्णुवद्वराय नमः कृत्तिवासनाय नमः कामाङ्कनाशनाय नमः देवदेवेशां श्रीकण्ठाय नमः हराय नमः पार्वतीप्रदे रुद्राय शिवाय नमः प्रसन्नपूर्णार्घ्यं समर्पयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे गणाध्यक्षाय बालचन्द्राय नमः महागणपते नमः प्रसन्नपूर्णार्घ्यं समर्पयामि यस्य स्मृत्याचनामुक्त्या पूजा च क्रियादिषु यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युताम् इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः याग्रच्छस्वरूप्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां पद्भ्यामुदरेण शश्च यत्स्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु कायेन वाचा वृथेन्द्रियर्वाध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै सदाशिवाय समर्पयामि अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रीयतां तत्सद्ब्रह्मार्पणमस्तु स्वस्ति श्रद्धां मेधां यशप्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं देहिमारोग्यं देहि मे परमेश्वर ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्थावदानिषकं सृजद्विश्वे देवासु उक्तवाचः पृथिवीमा द्रव्यामाहिकं वैर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै इतरोऽनुवदन्तु ॐ शान्तिः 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 हरिः ॐ